कुंभजलाय नमः ओम ह्रीं कुंभजलाय नमः ओम ह्रीं कुंभजलाय नमः ओम ह्रीं ह्रीं अरुण शनिगलाय नमः ओम ह्रीं ह्रीं चंद्रगाय नमः ओम ह्रीं ह्रीं वरुणकांतिकाय नमः ओम ह्रीं ह्रीं ज्योत्स्नाकाय नमः ऐं श्रीगलाय नमः ओम ह्रीं ह्रीं ओम ह्रींगलाय नमः ओम ह्रीं ह्रीं ओम मंगलाय नमः ओम ह्रीं ह्रीं ओम पूर्णागलाय नमः ओम ह्रीं ह्रीं अहापूर्णामृतागलाय नमः संपूज्या शंका चक्र धेनुयोमुद्रा प्रदक्षा शंखपीठे ब्रह्मावाहयामि शंकरदेव चंद्रवाहयामि शंकरदेव गंगावाहयामि यमुनावाहयामि सरस्वतीवाहयामि शंकरचंद्रार्कदेवतं कुक्षोरदेवतं पार्श्वे भास्करदेवत्यो अग्रे गंगा सरस्वती सोमरा सागरोत्पन्नो विष्णु भृदग्रस्वदेव हृदाग्राय पांचजन्य नमोस्तुते पृथिव्याम्यानि विद्यानि वासुदेव सुजाग्निया तस्मा शंकर प्रभु देवी शंकर मूलया समानम अभिमंत्रिया शंकोदकं महाकलशे किंचित्राय परस्तेनैव देवताम् आत्मानं यागोपकरणानि पूजाद्रव्याणि सम्प्रोक्ष्य पुनश्चङ्कं भूरिकामोमि श्री महाशंकाय नमः इति सम्पूज्य श्रीविद्या परिपूर्णवीरशिखरे बिन्दुत्रिकोणस्थिते वाणी श्रीगिरिजापतिशचरणे मध्ये शिवाकारके करुणारसात्ममयीं कामेश्वराङ्गस्थितां तां जीतिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। ॐ ऐं ग्लौं ऐं नमो भगवति वार्ताय वाराहि वाराहि ग्लौं जय नमो कुरुंधे नमो जुम्भे जुम्भे नमो स्तंभे स्तंभे नमो मोहे मोहिने नमो तमरुत्त प्रदुष्टानां सर्वेषां सर्वभाग्यचित्तचक्षुर्मुखगतिजिह्वा सम्मलं कुरु शीघ्रवश्यं कुरु ऐन्द्रौ ठः स्वाहा अस्मिन् पुष्पे वाराहि परदेवतामावाहयामि स्थापयामि पूजयामि आवाहनोत्थापनसन्निधापनसन्निधोत्तरसमुखीकरणमक्षरपरिमीकरणः प्रार्थना तेनु योनिमुद्रा प्रदर्श्य ओम आप्रीं क्रों जप्रं लंपं सुप्शं हंसं लक्षं होम अंगः श्री वाराहि परदेवता प्राणाः इह प्राणाः ओम आप्रीं क्रों जप्रं लंपं सुप्शं हंसं लक्षं होम अंगः श्री वाराहि परदेवता जीवै हस्तिनः ओम आप्रीं क्रों जप्रं लंपं सुप्शं हंसं लक्षं होम अंगः श्री वाराहि परदेवता सर्वेन्द्रियाणि सर्वत्वानि वाक्मनश्चक्षुश्रोत्रजिह्वाग्राण प्राणाः विभागक्षसुविचरतिष्ठन्तु स्वाहा अभुनीते पुनरस्मासुः चक्षुप्रप्रामिणोः देवभोगम् जीवोत्पत्तिं सूर्यं शरन् तमोदेवयास्पत्ति अमृतं वै प्राणाभुतमापप्राणानिव यथा स्थानमुपफलिते वाराख्यं वाजे नमः अस्मिन् बिम्बे स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ध्यानं श्रीविद्या परिपूर्णवीरशिखरे बिन्दुत्रिकोणस्थिते वाणी श्रीगिरिजापतिशचरणे मध्ये शिवाकारके कामाक्षीं करुणारसात्ममयीं कामेश्वराङ्गस्थितां तां जीतिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। श्रीवाराहि परदेवतायै नमः। ध्यायामि ध्यानं समर्पयामि। ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद तपोनिं विश्वतो दृष्ट्वा हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् पूज्यं भास्करबिम्बाभां भक्षतो भाग्यदायिनीम् आवाहयामि देवी श्रीवाराहि परदेवतां श्रीवाराख्यम्बायै नमः। आवाहयामि आवाहनं समर्पयामि। तामावहयातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे यङ्गामस्वं पुरुषानहौ नवरत्नोत्फुलं दिव्यं नानाशक्तिसमन्वितौ सिंहासनं प्रदास्यामि महासिंहासनेश्वरी श्रीवाराख्यम्बायै नमः। नवरत्नखचितस्वर्णसिंहासनं समर्पयामि। पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि अश्वपूर्णामृतमद्यां हस्तिराजप्रबोधिनीं श्रियं देवीमुपस्पये श्रीर्वा देवीर्विषदां
गृहादेव देवी श्री पवित्र जलनिर्मितौ पारयोत्तेव देवी श्री सिञ्जिन्मञ्जीर भूषयोः श्रीवाराक्यम्बायै नमः पादयोपाद्यं समर्पयामि ताम्नोऽस्मितां हिरण्यप्राकारामात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थिता पद्मवन्दान्तामिह पद्मये श्रियौ सुधासितुनयने दन्तमभ्यन्दयानिधे कोमलारुणपाणिभ्यां प्रकृत्यतां श्रीवाराक्यम्बायै नमः हस्तेष्वभ्यं समर्पयामि चन्द्राप्रभातां यशसा ज्वलन्तीं श्रियं लोके देवदत्तामुदारां तां पत्नीं शरणमहं प्रपद्ये लक्ष्मीर्मेणश्चरा स्वां द्रवे कर्पूरवासिदन्तोऽयं पवित्रं निर्मलं शुभं गृहाचमनार्थायं कमलगन्धी श्रीवाराक्यम्बायै नमः मुखेनाचमनीयं समर्पयामि वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधविद्वः तच्च फलानि तपसानुगन्तुमायान्तरायाश्च वाक्या अलक्ष्मीः दध्याद्यमाक्षिकक्षीरं मधुरं कृतसंयुतो मधुमक्कं गृहाणेदं महात्रिपुरसुन्दरी श्रीवाराक्यम्बायै नमः मधुमक्कं समर्पयामि ओमाप्यायुद्धमे तुदे विश्वरत्तो मरुष्ययम् गधिक्रामन्नो अकारुषं जिष्णोरत्वस्य भागिनः देवो भक्तविदोत्पुरः तच्छिद्रेण पवित्रेण वसोऽसूर्यस्य रश्मिभिः मधुमाता राजदे मधुक्षरन्ति सिन्धवः मधुरक्तमुदोषधि मधुमत्पार्थिमगोणजः मधुमान्नो वनस्पतिर्मधुमागुं वस्तु सूर्यः स्वादुपवस्वदिव्याय जन्मनि स्वादुर्मित्राय वरुणाय भाजमे बृहस्पतये मधुमागो अदाभ्यः पंचामृतैः पंचमन्त्रैः श्रावयामि गणेश्वरी विद्यामयी महादेवी महात्रिपुरसुन्दरी श्रीवाराक्यम्बायै नमः अमृतस्नानं समर्पयामि देवाय यज्ञं तन्वानाः अभद्रं पुरुषं पशुम् उपैतुमाद्देवगतः कीर्तिश्चमैराजः प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे पवित्रं जलं देवी मन्त्रैर्वैदिकतान्त्रिकैः सुगन्धवासिदन्ते भक्तानार्थौ प्रतिगृह्यः वाराक्यम्बायै नमः अनन्तरं शुद्धाचमनीयं समर्पयामि तं यज्ञं बलिः विप्रोक्षन् शुद्धिपादावज्येष्ठामलक्ष्मीर्नाशयाम्यहो अभूतमवृद्धिं च सर्वानन्दमे गृहात् कौसुम्बां परमं वेदं स्वर्णां चामराजितो मुक्तादातुलं शोणगञ्जुगन्धे पयाम्यहो श्रीवाराक्यम्बायै नमः शोणगञ्जुगार्थं पुष्पं समर्पयामि सर्वहुतः संवृतं वृषदाज्यं पशोगुस्तागुश्चक्रेवायव्यानो आरण्याग्राम्याश्रये श्रीगण्डचन्द्रं दिव्यं गन्ध ॐ गन्धप्रारान्तराधरुषां नित्यपुत्रां करीजी ईश्वरी गो सर्वभूतानां तामिहोपपये स्त्रियौ अनेकनिष्ठसम्पन्नं स्वर्णसूत्रनिर्मितौ कण्ठसूत्रं गृहाणेदौ सर्वसौभाग्यदायिनी श्रीवाराक्यम्बायै नमः कण्ठसूत्रार्थौ पुष्पं समर्पयामि माणिक्यमुक्ताबलविद्रोहैश्चकालस्पदैश्चाप्यद पुष्यरागैः वैडूर्यगोमेधिकभद्रनीलैः गृहादिव्याभरानमदः श्रीवाराक्यम्बायै नमः
पशुस्तस्मादजायत सत्यवसीमहि पशूनागं रूपमन्नस्य महिश्रीश्रयदायुजः रोचनागर कस्तूरी चंदन द्रवसंयुतो अंगरागं गृहाणाम्ब महात्रिपुरसुन्दरी श्रीवाराच्यम्बायै नमः श्रीगन्धविलेपनं समर्पयामि स्वर्णाभरणद्रव्यं पवित्रं शुभोर्जनो लक्ष्मीकरञ्जलिवेशि हरिद्राचूर्णं हरिद्राचूर्णं समर्पयामि मातुर्मुखमधेनेदौ पूर्णेन्दु तदुदानने अलङ्करोज्जलकं महासुर्गारणायिके रत्नजलकं समर्पयामि अक्षतान् धवलाकारान् शारीतन्दुलमिश्रमान् हरिद्राचूर्णसंयुक्तान् पूजार्थं प्रतिगृह्यताम् अक्षतान् समर्पयामि दूर्वाङ्कुरान् नव्याधिपति परमादित लसन्मरुगामिनी दुर्जना परमेश्वरी तुलसीनवनं समर्पयामि अष्टैश्वर्यप्रदं देवी सर्वकष्टनिवारणौ रम्यं बिल्वदलं मातस्तेर्पगे त्रिपुरसुन्दरी बिल्वदलं समर्पयामि तस्मादजायन्ता कर्तमेन प्रजा भूता मयि सम्भवकर्तः श्रियं वादय मे प्रियमातरं पद्ममालिनी मन्दारैः पारिजातैः जकेतकैः पादरैः शुभैः कमलैः करभैरैश्च पूजयामि गिरेश्वरी श्रीवाराच्यम्बायै नमः नानाविधपुष्पाणि समर्पयामि अथ पुष्पाक्षरैश्च पूजयिष्ये ॐ ह्रीं श्रीं भवस्य देवस्य पत्न्यै नमः ॐ ह्रीं श्रीं सर्वस्य देवस्य पत्न्यै नमः ॐ ह्रीं श्रीं ईशानस्य देवस्य पत्न्यै नमः ॐ ह्रीं श्रीं पशुपतेर्देवस्य पत्न्यै नमः ॐ ह्रीं श्रीं रुद्रस्य देवस्य पत्न्यै नमः ॐ ह्रीं श्रीं उग्रस्य देवस्य पत्न्यै नमः ॐ ह्रीं श्रीं भीमस्य देवस्य पत्न्यै नमः ॐ ह्रीं श्रीं महते देवस्य पत्न्यै नमः ॐ ह्रीं श्रीं वाराक्यै नमः ॐ ह्रीं श्रीं वराहवदनायै नमः ॐ ह्रीं श्रीं वाराहीदेव्यै नमः ముందు నమస్కారం చేసుకోండి ॐ ह्रीं श्रीं वररुद्रियै नमः ॐ ह्रीं श्रीं क्रोधाननायै नमः ॐ ह्रीं श्रीं जगदम्बायै नमः ॐ ह्रीं श्रीं कोलमुख्यै नमः ऐं गौं जगदम्बायै नमः ऐं गौं करुण्यै नमः ऐं गौं विश्वेश्वर्यै नमः ऐं गौं शक्तिन्यै नमः ऐं गौं चक्रिण्यै नमः ऐं गौं खड्गशूलगदाहस्तायै नमः ऐं गौं मुदलधारिण्यै नमः ऐं गौं हरसगादिसमायुक्तायै नमः ऐं गौं भक्तानामभयप्रदायै नमः ऐं गौं घोररूपायै नमः ऐं गौं इष्टार्थदायिन्यै नमः ऐं गौं गोदायै नमः ऐं गौं
అయిపోతుందా 2 రోజులు పంపించారు. कृष्णानुग्रहकारिण्ये नमः। ऐं ग्लौं सर्वशत्रुक्षयकराय नमः। ऐं ग्लौं शत्रुसाधनकारिण्ये नमः। ऐं ग्लौं शत्रुसाधनकारिण्ये नमः। ऐं ग्लौं शत्रुविद्वेषणकारिण्ये नमः। ऐं ग्लौं भैरवीप्रियाय नमः। ऐं ग्लौं मन्त्रात्मिकाय नमः। ऐं ग्लौं मंत्ररूपाय नमः। ऐं ग्लौं यन्त्ररूपिण्ये नमः। ऐं ग्लौं तन्त्ररूपिण्ये नमः। ऐं ग्लौं पीठात्मिकाय नमः। ऐं ग्लौं देवदेव्ये नमः। ऐं ग्लौं श्रेयस्कारिण्ये नमः। ऐं ग्लौं चिन्तितार्थप्रदायिन्ये नमः। ऐं ग्लौं भक्तलक्ष्मीविलासिन्ये नमः। ऐं ग्लौं समृद्धप्रदाय नमः। ऐं ग्लौं सम्पत्प्रदाय नमः। ऐं ग्लौं सोक्षकारिण्ये नमः। ऐं ग्लौं बाहुवाराक्ये नमः। ऐं ग्लौं स्वप्नवाराक्ये नमः। ऐं ग्लौं भगवत्ये नमः। ऐं ग्लौं ईश्वर्ये नमः। ऐं ग्लौं सर्वाराध्याये नमः। ऐं ग्लौं सर्वमयाये नमः। ऐं ग्लौं सर्वलोकात्मिकाय नमः। ऐं ग्लौं नासिक्ये नमः। ऐं ग्लौं बृहद्वाराही देव्यै नमः। उमाशिवश्रीवाराही परदेवतायै नमो नमः। नानाविधपरिमल पत्रपुष्पाक्षतां समर्पयामि। धूपमाग्रापयामि। దీపం దర్శయామి. అందరూ కూడా ఆ గుణ దీపాన్ని శ్రీమాత్రే నమః శ్రీ అనుకుంటూ గృణం అనుకుంటూ ఆ దీపాన్ని వెలిగించండి. చక్కగా అక్కడ బెల్లముకు దగ్గర ఉపాసిత జ్యోతిరూపశ్రీ ప్రత్యక్ష గుణదీపం దర్శయామి. దీపారాధన చేసి గంధము కుంకారం చేసుకోండి. ఐం గ్లౌం సుధాయే నమః. ఐం గ్లౌం సురేశాన్యే నమః. ఐం గ్లౌం బ్రహ్మాదివరదాయే నమః. ఐం గ్లౌం స్వరూపిణ్యే నమః. ఐం గ్లౌం సుధానామభయప్రదాయే నమః. ఐం గ్లౌం వరాహదేహసంభూతాయే నమః. ఐం గ్లౌం శ్రీవారావతే నమః. ఐం గ్లౌంతో పూజ చేసుకోండి. ఓం ఐం హ్రీం శ్రీం భవత్య దేవస్య వత్తే నమః. ఓం ఐం హ్రీం శ్రీం చరభక్త దేవస్య వత్తే నమః. ఓం ఐం హ్రీం శ్రీం విద్యావస్య దేవస్య వత్తే నమః. ఓం ఐం హ్రీం శ్రీం భగవతే దేవస్య వత్తే నమః. ఓం ఐం హ్రీం శ్రీం రుద్రస్య దేవస్య వత్తే నమః. ఓం ఐం హ్రీం శ్రీం ఉగ్రస్య దేవస్య వత్తే నమః. ఓం ఐం హ్రీం శ్రీం భీమస్య దేవస్య వత్తే నమః. ఓం మహతో దేవస్య వత్తే నమః. ఉపాసిత జ్యోతిరూపశ్రీ వారాహి పరదేవతాయే నమః. వారాక్యంబాయే నమః. ధూపమాగ్రాపయామి. స్థాపన ప్రత్యక్ష గుణదీపం దర్శయామి. గుణదీపం దర్శయామి. ధూపదీపానంతరం శుద్ధ ఆత్మయం సమర్పయామి. ఓం భూర్భువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో సన్నిభం
सत्यान्ते सुविरगो सूक्ष्मौ तस्मिन् सर्वं प्रतिष्ठितो मध्ये महालक्ष्मीर्विश्वाचिर्विश्वतो मुखः स्वग्रभद्विभजन्तिष्ठन्नारमजरत्कविः ूर्ध्वमनश्चारे रश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादनमस्तकः तस्य मध्ये वह्निशिखा अनियोर्ध्वाव्यवस्थितः नीरतो जलमध्यस्ताद्विद्युल्लेखे भास्वरा शोकवर्तन्वे पीताभाः सत्यरूपमा सत्याशिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्म सशिवः हरिश्चेन्द्रस्तोऽक्षरः परमस्वराट् योगां विश्वं वेद भगवान् प्रजावान् पशुमान् भवति चन्द्रमा अवां पुष्पौ भगवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति वायुर्वा अवामायतनो आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति अभो वै वायोरायतनो आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वै तपन्नपामायतनम् आयतनवान् भवति शतवद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतवद आयतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति चन्द्रमा अपामायतनो आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद आयतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनो आयतनवान् भवति यः पर्जन्यश्चायतनं वेद आयतनवान् भवति आपो वै पर्जन्यश्चायतनो आयतनवान् भवति य एवं वेद आयतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुरभो प्रतिष्ठिता वेद एव तिष्ठति चिन्तद्विष्णोर्परमाहुः आवेत्ति किं परायणम् एको यत्थारयद्देवः जगति रोदसी उभे वाताद्विष्णोर्परमायुः अक्षरादीप्तिरुच्यते त्रिपदात्थारयद्देवः कृष्णोरेकमुत्तमम् आतनुष्वप्रतनुष्व प्रमादमसन्दमा आदित्ये चन्द्रवर्णानाम् प्रमादेहि यः पुमान् एतद्दिक्तगो सूर्यगणो श्रवसेन सङ्गृहे वारादं जनयाग्रेग्न्यो एको रुद्र उच्यते ॐ अवैतं विष्णवे जगन्निर्भवने यज्ञो वै विष्णुः यज्ञ एवं ततः प्रमुतिष्ठते गोत्रजुहोते विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो
यतनयाय शय्यो युष्मानिनो दुःखः जातमे दत्तिं धन्दनः रनुसञ्चरेव नागस्य पृष्ठमपि संवसानो प्रदारोहयामि जगदारोहयामि समस्ता पूर्णाव्याधि दस्यां देवस्त्रमन्त्रहीनौ क्रियाहीनं भक्तिहीनं महेश्वरेश्वरितं मयादेवी परिपूर्णं तदस्मदे साधुवा साधुवा कर्मयत्यदाचरितं शुभेन्द्रवकृतं सर्वं ज्ञात्वा क्षमस्व परमेश्वरे प्रातःप्रभृतायान्तं सायाति प्रातरं सदा यत्करोमि जगन्मातः तदस्तु तव भोजनं साधुवा साधुवा कर्मयत्यदा चरितं शुभे तव कृत्यं सर्वं ज्ञात्वा क्षमस्व परमेश्वर्येन ध्यानवाहनादिषोडशोपचारपूजनेन वाराहि उत्तरपरात्रयागोत्सवाख्यने कर्मणि उत्तमदुना सायङ्कालार्चनेन गुणदीपाराधनेन च यथाशक्ति भोगोपचारैश्च भगवती सदात्मिका सर्वं श्री वाराहि परदेवता दिव्य श्री चरणारविन्दार्पणमस्तु सद्गुरु परदेवता परब्रह्मार्पणमस्तु హోమం దగ్గర కూర్చున్న వాళ్ళందరూ కూడా నా దగ్గరికి వచ్చి ప్రసాదాన్ని స్వీకరించండి. మిగతా వాళ్ళందరూ శివాలయం దగ్గర పుష్పాలు కుంకుమ తీర్థము పాతకలు పెడుతున్నారు. అక్కడికి వెళ్ళి మీరు పేపర్ కాల్చుకోండి.